सर्वेभ्यो नमः। वरदराजस्य गुरुः कः? भट्टोजिदीक्षितः, धर्मकीर्तिः, पाणिनिः, वामनः। भट्टोजिदीक्षितः। वरदराजस्य जीवनकालः कः मन्यते? प्रथमा शताब्दी, पंचमी शताब्दी, विंशी शताब्दी, सप्तदशी शताब्दी। सप्तदशी शताब्दी। वरदराजस्य पितुः नाम किम्? उपवर्षः, भोजराजः, दुर्गातनयः, दक्षः। दुर्गातनयः। वरदराजेन लिखितः ग्रन्थः नास्ति। गीर्वाणपदमञ्जरी, मध्यसिद्धान्तकौमुदी, सारसिद्धान्तकौमुदी, प्रौढमनोरमा। प्रौढमनोरमा। अयं ग्रन्थः वरदराजस्य गुरोः भट्टोजिदीक्षितस्य विद्यते। वर्णसमाम्नाये हकारादिषु अकारः किमर्थः? गणनार्थः, उच्चारणार्थः, इत्संज्ञार्थः, मंगलार्थः। वर्णसमाम्नाये अर्थात् माहेश्वर सूत्रेषु हकारादिषु अकारः किमर्थः? हकारादिषु अकारः उच्चारणार्थः। चतुर्दश सूत्रेषु कुत्र इत्संज्ञकः अकारः? अयुण् मध्ये, लण् मध्ये, हल् मध्ये, हयवरट् मध्ये। लण् मध्ये तु इत्संज्ञकः। प्रत्येकं माहेश्वरसूत्रे अन्त्यस्य वर्णस्य नाम किम्? नाम अर्थात् संज्ञा। इत् संहिता, घ पद। एषामन्त्या इतः, इत् संज्ञा, इत् नाम। माहेश्वरसूत्रेषु कः वर्णः द्विवारं पठितः? का वर्णः, या वर्णः, प वर्णः, ह वर्णः। ह वर्णः द्विवारम् उच्चरितः। हयवरट् इति सूत्रे, पुनः अन्तिमे चतुर्दशे हल् इति सूत्रे। हलन्त्यम् इति सूत्रे कति पदानि सन्ति? एकं, द्वे, त्रीणि, चत्वारि। द्वे पदे स्तः। हल् अन्त्यम्। हलन्त्यम् इति सूत्रस्य प्रत्येकं पदे विभक्तिवचननिर्देशः कः? का विभक्तिः, किञ्च वचनम्? प्रथमैकवचनान्तं, द्वितीयैकवचनान्तं, तृतीयैकवचनान्तम्, अव्ययपदम्। प्रथमैकवचनान्तम्।
सूत्रस्य अर्थबोधाय पूर्वसूत्रेभ्यः आवश्यकपदानां ग्रहणं किमुच्यते? मण्डूकप्लुतिः, अनुवृत्तिः, सूत्रवृत्तिः, शङ्करी। पूर्वसूत्रेभ्यः आवश्यकपदानां ग्रहणम् अनुवृत्तिः भवति। हलन्त्यम् इति सूत्रे कयोः पदयोः अनुवृत्तिः? उपदेशे इत् अन्त्यम् इत् हल् अव्ययपदम्। उपदेशे इत् अनयोः द्वयोः पदयोः अनुवृत्तिः हलन्त्यम् इति सूत्रस्य समग्रार्थाय आवश्यका वर्तते। हलन्त्यम् इति सूत्रे कयोः पदयोः अनुवृत्तिः? उपदेशे इत् अन्त्यम् इत् हल् अव्ययपदम्। उपदेशे तथा इत् अनयोः पदयोः अनुवृत्तिः हलन्त्यं सूत्रस्य पूर्णम् अर्थं ज्ञातुम् आवश्यकी वर्तते। कस्मात् सूत्रात् उपदेशे इत् इति द्वयोः पदयोः अनुवृत्तिः? आदेशप्रत्ययोः न विभक्तौ तुस्माः उपदेशे जनुनासिक इत् एषामन्त्या इतः। कस्मात् सूत्रात् उपदेशे तथा इत् द्वयोः पदयोः ग्रहणं कृतम्? उपदेशे जनुनासिक इत्। अष्टाध्यायी क्रमानुसारं हलन्त्यम् इति सूत्रात् पूर्वम् उपदेशे जनुनासिक इत् इति सूत्रं पठितमस्ति। अतः तस्मात् सूत्रात् उपदेशे तथा इत् द्वयोः पदयोः अनुवृत्तिः हलन्त्यं सूत्रे आगता। हलन्त्यम् इति कीदृशं सूत्रम्? संज्ञासूत्रं, परिभाषासूत्रं, विधिसूत्रं, नियमसूत्रम्। हलन्त्यमिति कीदृशं सूत्रम्? संज्ञासूत्रम्। यतो हि एतत् सूत्रम् इतसंज्ञां करोति। हलन्त्यं सूत्रेण का संज्ञा क्रियते? संयोगसंज्ञा, सवर्णसंज्ञा, इत्संज्ञा, पदसंज्ञा। इतसंज्ञा सूत्रं हलन्त्यं वर्तते। सूत्रं कतिविधं भवति? एकविधं, त्रिविधं, चतुर्विधं, षड्विधम्। सूत्रं षड्विधम्। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रं मतम् इति। सूत्रस्य प्रकारः नास्ति। विधिसूत्रं, प्रत्ययसूत्रम्, अतिदेशसूत्रम्, अधिकारसूत्रम्। प्रत्ययसूत्रमिति सूत्रस्य प्रकारः नास्ति, यतो हि श्लोकः पूर्वमेव पठितः वर्तते। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च।
अतः सूत्रस्य प्रकारः नास्ति प्रत्ययसूत्रम्। उपदेशे अन्त्यं हल् इत् स्यात् सूत्रवृत्तिः कस्य सूत्रस्य अस्ति? नीचैरनुदात्तः उच्चैरुदात्तः तस्य लोपः हलन्त्यम्। हलन्त्यं सूत्रस्य एषा सूत्रवृत्तिः वर्तते। धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशा उपदेशा प्रकीर्तिताः। श्लोके कस्य अर्थः प्रकटितः? इत्संज्ञायाः अर्थः व्याकरणस्य भाषायाः आद्योच्चारणस्य। आद्योच्चारणस्य यतोहि उपदेश आद्योच्चारणम्। आद्योच्चारणे केषां गणना भवति तदर्थम् अयं श्लोकः विद्यते। धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनम् आगमप्रत्ययादेशा उपदेशा प्रकीर्तिताः। धातुसूत्रगणोणादि अस्मिन् श्लोके सूत्रपदस्य कः अर्थः? पाणिनिसूत्राणि, छन्दस्सूत्राणि, शिवसूत्राणि, ज्योतिषसूत्राणि। शिवसूत्राणि केवलं माहेश्वरसूत्राणि एव सूत्रपदस्य अर्थः अत्र अस्मिन् श्लोके वर्तते। धातुसूत्रगणोणादि वाक्य अस्मिन् श्लोके वाक्यपदस्य कः अर्थः? वेदवाक्यं, वार्तिकं, टीका, व्याख्या। वार्तिकम् वार्तिककारः कात्यायनः। तस्यैव अपरं नाम वररुचिः अपि अस्ति। पुनः वाक्यकारं वररुचिम् इति उक्तिः अपि वर्तते। वार्तिककारः वाक्यकारः वा वररुचिः अथवा कात्यायनः आसीत्।